इदानीं श्रूयते? हरि ओम्। अधुना श्रूयते। अधुना वयम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आबाहुपुरुषाकारं शङ्खचक्रासिधारिणं सहस्रशिरसं श्वेतं प्रणमामि पतञ्जलिम्। तत्कर्म यन्नबन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्। सर्वेभ्यः हार्दं स्वागतम्। इतः परं मातृश्री अनुवर्तिष्यति। नमस्काराः सर्वेभ्यः। श्रीगुरुभ्यो नमः। एतावता अस्माभिः किं दृष्टम् इत्युक्तौ शब्दानुशासनं नाम किं, शब्दानुशासनम् इतः अधिक्रियते इति अवगतम्। अपि च शब्दशब्देन किं विवक्षितम् इत्यादि विचाराः ज्ञाताः अस्माभिः। शब्दशब्देन किं विवक्षितम् इति ह्यः अस्माभिः दृष्टम्। किं विवक्षितम् इत्युक्तौ ध्वनिना अभिव्यङ्ग्यः अर्थस्य अभिव्यञ्जकः यः वर्तते स्फोटः, सः शब्दशब्देन विवक्षितः। अथवा तत्र लोके ध्वनिः इत्यनेन शब्दं कुर्वन् माणवकः इत्यादि उदाहरणैः अस्माभिः ज्ञातं यत् तत्र ध्वनिः यः लोके शब्दः इति प्रयुज्यते सः प्रकृतशास्त्रे शब्दशब्देन विवक्षितः। तादृशस्य शब्दस्य अनुशासनम् अत्र शास्त्रे क्रियते इति अस्माभिः दृष्टं। शब्दानुशासनम् अधिकृतं वेदितव्यम्। अथ शब्दानुशासनम् इत्यतः शब्दशब्देन किं विवक्षितम् इत्यादि विचाराः दृष्टाः। अद्य व्याकरणाध्ययनस्य साक्षात् प्रयोजनं शब्दानुशासनमिति अस्माभिः उक्तमासीत्। तर्हि शब्दानुशासनस्य प्रयोजनानि कानि इति इतः परम् उच्यते भाष्यकारैः। व्याकरणाध्ययनस्य साक्षात् प्रयोजनं शब्दानुशासनं। शब्दानुशासनस्य किं प्रयोजनम् इत्युक्तौ रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इत्युच्यते। तत्र रक्षश्च ऊहश्च आगमश्च लघुश्च असन्देहश्च रक्षोहागमलघ्वसन्देहाः। इदं रक्षोहागमलघ्वसन्देहाः शब्दानुशासनस्य प्रयोजनम् इत्युच्यते। तत्र प्रयोजनशब्दः यः वर्तते सः प्रयोजकपरः अपि च प्रयोजनपरः अपि। तत्र प्रयोजनशब्दस्य कथं व्युत्पत्तिः का इत्युक्तौ द्विधा व्युत्पत्तिः वक्तुं शक्यते। प्रयुज्यते असौ इति प्रयोजनं, प्रयुज्यते अनेन इति प्रयुज्यते अनेन इति प्रयोजकः, प्रयुज्यते असौ इति प्रयोजनं। तत्र शब्दानुशासनद्वारा रक्षा इत्युक्तौ वेदानां रक्षणं भविष्यति। एवं ऊहः इति रक्ष ऊह इत्येतानि शब्दानुशासनस्य प्रयोजनानि भवितुमर्हन्ति। परन्तु आगमः यः वर्तते सः आगमः इत्युक्तौ वेदः इत्यर्थः। वेदः तत्र किं भवितुं नार्हति इत्युक्तौ प्रयोजनं भवितुं नार्हति। व्याकरणाध्ययनं कर्तुं प्रयोजकः भवति आगमः इत्युक्तौ वेदः। तस्मादत्र प्रयोजनशब्दः यः प्रयुज्यमानः सः प्रयोजकपरः एवं प्रयोजनपरः अपि। एवं पूर्वम् एकं वाक्यं त्यक्तं प्रायः, तदेकवारं वदामि। कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति आक्षेपः कृतः। तर्हि इदानीं
शब्दानुशासनस्य प्रयोजनानि कानि इति प्रश्नः। कुतः अयं प्रश्नः इत्युक्तौ तत्र कर्म द्विधा वर्तते, नित्यं कर्म अपि च काम्यं कर्म इति। इदं व्याकरणाध्ययनमिति कर्म खलु इत्युक्तौ क्रिया। इयं क्रिया नित्यं कर्म वा अथवा काम्यं कर्म वा इति प्रश्नस्य आशयः। तदेव उक्तं, पश्यन्तु। कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति भाष्यपङ्क्तिः। तदुत्तरं प्रदीपे कानि पुनरिति किं सन्ध्योपासनादिवत् व्याकरणाध्ययनं नित्यं कर्म अथ काम्यं कर्म इति प्रश्नः। अवगतं वा? हरि ओम्। श्रूयते खलु? श्रूयते, अवगतम्। हा, अस्तु। तदनन्तरं पुनः उत्तरमुच्यते। रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति। इत्युक्तौ व्याकरणाध्ययनस्य किं प्रयोजनं, शब्दानुशासनस्य किं प्रयोजनम् इत्युक्तौ रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति। तत्र तदेव उक्तं, प्रयोजनशब्दः प्रयोजकपरः अपि प्रयोजनपरः अपि। प्रयुज्यते असौ इति प्रयोजनम् इत्यनेन रक्ष ऊह इत्यनयोः ग्रहणं भवति। अग्रे अन्येषामपि आगमस्य तावत् प्रयोजक इत्यनेन इत्युक्तौ प्रयुज्यते अनेन इति करणव्युत्पत्त्या आगमस्य ग्रहणं भविष्यति। एवं रक्षोहागमलघ्वसन्देहाः प्रयोजनं, रक्षश्च ऊहश्च आगमश्च लघु च असन्देहश्च रक्षोहागमलघ्वसन्देहाः इति समासः। तत्र प्रथमं इदानीम् इतः परं प्रत्येकं प्रयोजनं विशदीकृत्य उच्यते। प्रथमं प्रयोजनं किमुक्तम् इत्युक्तौ रक्षार्थम् अध्येयं व्याकरणम् इत्युक्तम्। का नाम रक्षा इत्युक्तौ रक्षा नाम रक्षणम् इत्यर्थः। वेदानां रक्षणार्थम् इत्युक्तौ व्याकरणस्य अध्ययनं कर्तव्यम्। शब्दानाम् अनुशासनं वेदानां रक्षणार्थं कर्तव्यम् इत्युच्यते। कुतः कर्तव्यम् इति चेत् लोके यथा लोप आगमादयः लौकिकशब्देषु वर्तन्ते तद्वत् वेदे अन्यदृशः एव लोपः आगमः इत्यादिकं वेदे वर्तते। तन्न यदि वयं ज्ञास्यामः तर्हि लोपम् अथवा आगमं च निमित्तीकृत्य यः स्वरः उच्यते सः स्वरः अपि नैव ज्ञातुं शक्यते। यद् वयं जानीमः, वेदः तावत् स्वरमधिकृत्यैव तिष्ठति। यदि स्वरे दोषाः भविष्यन्ति तर्हि यः अर्थः अभीप्सितः तेन वाक्येन सः अर्थः नैव ज्ञायते इति कृत्वा किञ्चित् अन्यदेव स्यात्। इत्युक्तौ दोषभाग् भवेम वयं। तस्मात् वेदानां रक्षणार्थं लोप आगम वर्णविकारादीनां ज्ञानं भवेत्। तच्च ज्ञानं व्याकरणाध्ययनेन एव भविष्यति इति कृत्वा वेदानां रक्षणार्थं शब्दानाम् अनुशासनं कर्तव्यम् इत्युच्यते। यदि एवं शब्दानुशासनं नैव ज्ञायेत, यः अवैयाकरणः सः तु ज्ञातुं न शक्नोति। सः ज्ञातुं न शक्नोति इति कृत्वा वेदस्थ पदानां विषये भ्रमः स्यात् तस्मै। भ्रमः स्यादिति कृत्वा यः अवैयाकरणः तस्मै वेदार्थस्य सम्यक् अवगमः न स्यात्, अपि च वेदानां रक्षणम् अपि कर्तुं न शक्नोति सः इति कृत्वा वेदानां रक्षणार्थम् अध्येयं व्याकरणम् इत्युच्यते। तत्र लोप आगमयोः किम् उदाहरणं, कथं वर्तते वेदे लोपः आगमश्च
वैदिकशब्देषु कथं वर्तते इत्यत्र एकम् उदाहरणं पश्यामः। तत्र सिद्धिः इत्युक्तौ पदानां व्युत्पत्तिः व्याकरणेन ज्ञायते इति वयं जानीमः। तत्र यथा लोके गच्छति इति शब्दः प्रयुज्यते। गच्छति इति शब्दस्य किं मूलं? गच्छति इति एकस्य शब्दस्य न, यानि यानि पदानि अस्माभिः प्रयुज्यन्ते तत्र किं मूलं किम् इत्युक्तौ उभयं प्रकृतिः इत्युच्यते। प्रकृतिः का इत्युक्तौ प्रकृतौ द्विविधं, धातुः प्रातिपदिकम् इति। यदि धातोः तावत् तिङ् प्रत्ययाः भवन्ति, प्रातिपदिकस्य तावत् सुप् प्रत्ययाः भवन्ति। कुतः एते तिङ् प्रत्ययाः सुप् प्रत्ययाः इत्युक्तौ तत्र अपदं न प्रयुञ्जीत इति एकः नियमः वर्तते। इत्युक्तौ संस्कृतभाषायां केवलं वेदे इति न, लोकेऽपि पदस्यैव प्रयोगः कर्तव्यः। अस्माभिः अन्यत्र भाषासु दृश्यते, यथा कन्नडभाषायां वा अथवा हिन्दीभाषायां वा तत्र पदानि इत्युक्तौ तत्र पदानां संस्कारविषये महान् विचारः तत्र भाषासु कृतश्चेदपि न ज्ञायते, परन्तु व्याकरणे तावत् नियमः वर्तते, पदस्यैव प्रयोगः कर्तव्यः इति। तर्हि पदं नाम किम् इत्युक्तौ तत्र पाणिनिः नियमं करोति सुप्तिङन्तं पदम् इति। इत्युक्तौ सुबन्तं तिङन्तं च पदं भवति। तादृशं सुबन्तं तिङन्तं यद्वर्तते तस्यैव प्रयोगः कर्तव्यः इति नियमनं करोति पाणिनिः। अतः तत्र ये धातवः तेभ्यः तिङ् प्रत्ययाः भवन्ति। यदि तिङ् प्रत्ययाः भवन्ति तर्हि तत् तिङन्तं पदं भवति। तस्यैव तिङन्तस्य पदस्यैव लोके प्रयोगः कर्तव्यः। गच्छति इति तिङन्तं पदं, तस्यैव प्रयोगः कर्तव्यः। केवलं गच्छ इति वा अथवा तिबिति वा प्रयोगः भवितुं नार्हति। एवमेव राम इति प्रातिपदिकं, तस्य सुप् इति कश्चन प्रत्ययः, सः प्रत्ययः भवति चेत् रामः इति सुबन्तं पदम् उत्पन्नं भवति। तस्यैव रामः इति सुबन्तस्य पदस्य प्रयोगः कर्तव्यः, न तु राम इति केवलस्य प्रातिपदिकस्य। एवं पदव्युत्पत्तिप्रक्रिया व्याकरणशास्त्रे उच्यते। तादृशप्रक्रियायाम् आगमाः, लोपाः, एवं अतिदेशः, आदेशः इत्यादि क्रियाः तत्र क्रियन्ते। लोकेऽपि क्रियते, वेदेऽपि क्रियते। परन्तु यथा लोके आगमविकारादयः, आगमविकारलोपादयः भवन्ति तद्वद् वेदे न भवन्ति। वेदस्य नियमाः ईषदिव भिन्नाः भविष्यन्ति। तादृश वेदगतनियमाः यदि शब्दानुशासनेन ज्ञायन्ते तर्हि वेदेन यः अर्थः अभीप्सितः सः अर्थः ज्ञातुं शक्यते। अपि च लोपं निमित्तीकृत्य वा वर्णविकारं निमित्तीकृत्य वा आगमं निमित्तीकृत्य वा यः स्वरः विधीयमानः सः स्वरः अत्र भवति इति यः वैयाकरणः सः एव ज्ञातुं शक्नोति इति कृत्वा यः वैयाकरणः सः एव वेदानां रक्षणं कर्तुं शक्नोति। तस्मात् रक्षार्थं शब्दानाम् अनुशासनं कर्तव्यम् इत्युच्यते। उदाहरणं पश्यामः। तत्र अदुह्र इति किञ्चित् तिङन्तं पदम्। इदं पदं लोके न दृश्यते, वेदे एव दृश्यते। तस्य पदस्य व्युत्पत्तिः का इति, व्युत्पत्तिः कथम् इति पश्यामः। तत्र दुह इति धातुः, दुह प्रपूरणे इति धातुः, धातोः लुङ् लुङ् च इत्यनेन क्षम्यतां लुङ् न लङ् च इत्यनेन अनद्यतने लङ् इत्यनेन लङ् प्रत्ययः विधीयते। अद्यतनं न अद्यतनम् अनद्यतनम्, अनद्यतने अर्थे लङ् इति प्रत्ययः विधीयते। तत्र दुह लङ् प्रक्रियायाः विषये ज्ञानं वर्तते इति मन्ये। ज्ञायते खलु? आं महोदय। आम्। एतावता उक्तम् अवगतम्? अवगतम्। लकाराणां विषये ज्ञायते खलु? ज्ञायते। दशलकार
एवं दशलकाराः सन्ति। सम्यक् सम्यक्। दशलकाराः सन्ति। दशसु लकारेषु लङ् लकारः अपि अन्यतमः। अनद्यतने अर्थे सः लकारः विधीयते। एवं दुः धातोः लङ् इति लकारः ततः लुङ् लङ् लृङ्ष् वडुदात्तः इत्यनेन लङ् लकारः इति मत्वा अडागमः विधीयते। सः च अट् टिदिति कृत्वा धातोः आदौ विधीयते आद्यन्तौ टकितौ इत्यनेन सूत्रेण। तदा अट् दुः इति स्थिते ततः लस्य स्थाने लस्य तिप्तश् झि सिप्तस्थ मिप्पस् मस् इत्यनेन सूत्रेण तिप् प्रत्ययः प्रकृते अस्माभिः बहुवचनं विवक्षितम् अयञ्च अत्र च आत्मनेपदित्वं विवक्षितम्। अतः झ इति प्रत्ययः विधीयते। त आतां झ इत्यत्र बहुवचनविवक्षायां बहुवचनप्रत्ययः यः झ सः विधीयते। इदानीम् अट् दुः झ इति स्थिते तत्र अट् इत्यत्र टकारस्य इत्संज्ञा अ दुः त अ दुः झ इत्यवस्थायाम् आत्मनेपदे श्वनतः इति एकं सूत्रं वर्तते। तेन सूत्रेण आत्मनेपदे श्वनतः इत्यनेन झकारस्य स्थाने अत् इति आत्मनेपदप्रत्ययः विधीयते। सर्वासां समीपे तत्र अष्टाध्यायी.com इति एकम् ऐप् वर्तते। तस्य परिचयः वर्तते वा? आम्। हरि ओम्। तत्र बहु समीचीनतया धातूनां विषये वा अथवा सूत्राणां विषये वा ज्ञायेत प्रायेण सर्वेभ्यः। तथापि एकवारं वच्मि। सूत्रार्थाः सर्वेपि सूत्रार्थाः समीचीनतया तत्र दीयन्ते। काशिकाम् आधारीकृत्य भाष्यमपि तत्र प्राप्तुं शक्नुमः वयं। सिद्धान्तकौमुदी बालमनोरमा तत्त्वबोधिनी इत्यादि विचाराः तत्र सम्यक् निरूपिताः सन्ति। इत्युक्तौ सूत्रार्थाः सम्यक् ज्ञायन्ते तत्र। अतः यदि सूत्रार्थाः अत्र नैव ज्ञायन्ते तर्हि एकवारं तद् ऐप् गत्वा सूत्रार्थं ज्ञास्यामः। प्रकृते आत्मनेपदे श्वनतः इति सूत्रम् आत्मनेपदस्य विषये अनदन्तात् अङ्गात् परस्य प्रत्ययस्य झकारस्य अत् इत्यादेशः विधीयते। प्रकृते झ इत्यस्य स्थाने अत् इत्यादेशः विहितः। झस्य स्थाने अत् इत्यादेशे अ दुः अत् इति जातम्। अस्याम् अवस्थायां लोपस्तु आत्मनेपदेषु इति एकं सूत्रं वर्तते। लोपस्त्वात्मनेपदेषु इत्यनेन सूत्रेण अत् इत्यत्र यः तकारः तस्य लोपः विधीयते। लोपे कृते अ दुः अ इति जातम्। तदुत्तरं बहुलं छन्दसि इत्यनेन सूत्रेण छन्दसि विषये बहुलं रुट् इति आगमः विधीयते। टित्वात् अकारस्य इत्युक्तौ अति इत्यत्र यः शिष्टः अकारः तस्य विधीयमानः रुटागमः तस्य आद्यवयवः भवति। आदौ भवति इति कृत्वा अदुः रुट् अ इति जातम्। रुट् इत्यत्र उकारस्य उपदेशः वर्तते। अतः उपदेशे अजनुनासिक इत् इत्यनेन इत्संज्ञा तस्य लोपः इत्यनेन लोपश्च। टकारस्य हलन्त्यम् इत्यनेन इत्संज्ञा तस्य लोपः इत्यनेन लोपश्च। एवं अदुः ऋ अ इति जाते अदुह्र इति पदं सम्पन्नम्। ज्ञातं वा? हरि ओम्। प्रक्रिया अवगता वा? प्रक्रियायाः अवगमः जातः इति मन्ये। एवम् अदुह्र इति पदम् उत्पन्नम्।
ततः अत्र यः आत्मनेपदेष्वनतः इत्यनेन यः तकार अत् इति आगमः विहितः, एवं लोपस्तु आत्मनेपदेषु इत्यनेन यः लोपः विहितः तकारस्य, अपि च बहुलं छन्दसि इत्यनेन छन्दस्यैव विहितः यः रुडागमः, सः यः वैयाकरणः वर्तते सः एतादृशान् आगम लोपादीन् यः वैयाकरणः सः एव ज्ञातुं शक्नोति, न अन्ये ज्ञातुं न शक्नोति इति कृत्वा अन्यैः वेदस्य रक्षणं कर्तुं न शक्यते इति कृत्वा रक्षार्थम् अध्येयं व्याकरणम् इत्युच्यते। एवं द्वितीय इतोपि एकं वर्णविकारः इत्युच्यते। वर्णस्य विकारः वर्णविकारः शब्देषु कदाचित् आदेशादिना यः पूर्वमासीत् शब्द इत्युक्तौ धातुरूपत्वं यदासीत् तन्न भवति, तस्य स्थाने अन्यस्य कस्यचित् आदेशः भवति चेत् सः विकारः इत्युच्यते। ईदृशः विकारः यः वैयाकरणः सः एव ज्ञातुं शक्नोति। तत्र यत् उदाहरणार्थं उद्ग्राभञ्च निग्राभञ्च इति वेदे प्रयोगः दृश्यते। तत्र उत् इत्युपसर्गपूर्वक ग्रह उपादाने इति धातोः घस् प्रत्ययः विधीयते। उद्ग्राभ निग्राभौ च छन्दसि सृगुद्यमन निपातनयोः इत्यनेन सूत्रेण घञ् प्रत्ययः विधीयते। इति वचनेन घञ् प्रत्ययः उत् उपसर्गपूर्वक ग्रहधातोः घञ् प्रत्ययः विधीयते। घञ् प्रत्यये घकारस्य लशक्व तद्धिते इत्यनेन प्रत्ययादौ विद्यमानाः लकार शकार कवर्गाणाम् इत्संज्ञा विधीयते। लशक्व तद्धिते इत्यनेन प्रकृते घकारः कवर्गे अन्तर्भवति इत्यस्मात् तस्य इत्संज्ञायां तस्य लोपः इत्यनेन लोपः। ञकारस्य तावत् सम्यक् हलन्त्यम् इत्यनेन इत्संज्ञा तस्य लोपः इत्यनेन लोपश्च। अकारः शिष्टः। उत् ग्रह अ इति स्थिते अत उपधायाः इत्यनेन ञिति निति प्रत्यये परतः उपधायाः अकारस्य उपधा इत्युक्तौ अन्त्यात् अलः पूर्वस्य उपधा इति संज्ञा। प्रकृते ग्रह इत्यत्र अन्त्यः अल् हकारः, तस्मात् पूर्वः यः अकारः तस्य उपधा इति संज्ञा वर्तते। तस्मात् प्रकृते घञ् इत्यत्र घञ् प्रत्ययः ञित् प्रत्ययः इति कृत्वा तस्मिन् ञिति प्रत्यये परतः उपधायाः अकारस्य वृद्धिः विधीयते। वृद्धिसंज्ञा केषाम् इत्युक्तौ वृद्धिरादैच् इत्यनेन आ ऐ औ इत्येतेषां वृद्धिसंज्ञा। तस्मात् प्रकृते स्थानेन्तरतमः इत्यनेन वृद्धिवर्णः आकारः अकारस्य स्थाने आदिश्यते। तदा च उत् ग्राह अ इति भवति। उत् ग्राह अ इत्यवस्थायां हृग्रहोर्भश्छन्दसि इति एकं सूत्रं वर्तते। तेन सूत्रेण हृग्रहोः हृधातोः ग्रहधातोश्च भकारः आदिश्यते छन्दस्यैव। तस्य भकारः कुत्र आदिश्यते इत्युक्तौ हस्येति वक्तव्यम् इति वचनात् ग्राह इत्यत्र यः हकारः वर्तते तस्य हकारस्य स्थाने भकारस्य आदेशः विधीयते। एवं हकारस्य स्थाने भकारादेशे कृते उत् ग्राह अ इति जाते। ततः हम इति किञ्चित् योज्यते। एवं उद्ग्राभम् इति रूपं सिद्धं भवति। अत्र यः वर्णविकारः जातः इत्युक्तौ अहं यत्र तत् स्थानं वर्तते तत् स्थानं केवलं प्रदर्शयामि। ग्रह इत्यत्र हकारस्य स्थाने भकारादेशः कृतः इति कृत्वा छन्दस्यैव अयं भकारादेशः कृतः। अत्र वर्णस्य विकारः जातः।
एवं वर्णविकारं यः वैयाकरणः वर्तते सः एव ज्ञातुं शक्नोति न अन्ये इति कृत्वा यः अवैयाकरणः तस्मै अत्र भ्रमः स्यात् किमत्र कार्यं जातं ग्रहधातोः भकारः कथम् इत्यादि संशयाः तस्मै स्युः इति कृत्वा सः तेन उद्ग्राभञ्च निग्राभञ्च इति वाक्येन यः अर्थः अभीप्सितः सः अर्थः ज्ञातुं नैव शक्यते अवैयाकरणेन तस्मात् अध्येयं व्याकरणम् इत्युच्यते एवं लोप आगम वर्ण विकारान् यः सम्यक् ज्ञातुं शक्नोति वैयाकरणः सः एव वेदानां रक्षणं कर्तुं शक्नोति इत्यस्मात् रक्षार्थम् अध्येयं व्याकरणम् इत्युक्तौ शब्दानुशासनं ज्ञातव्यं शब्दानुशासनज्ञानार्थं व्याकरणस्य अध्ययनं कर्तव्यम् इत्युक्तम् अवगतम् अवगतम् आम् पठामि एकवारं मूलम् इत्युक्तौ भाष्यं रक्षोहागमलघ्वसन्देहाः प्रयोजनम् रक्षार्थं वेदानाम् अध्येयं व्याकरणम् लोप आगम वर्ण विकारज्ञः हि सम्यक् वेदान् परिपालयिष्यति इति यः वेदानां परिपालनं कः कर्तुं शक्नोति इत्युक्तौ लोप आगम वर्ण विकारज्ञः वर्णविकारान् यः जानाति सः एव सम्यक् वेदानां परिपालनं कर्तुं शक्नोति तस्मात् रक्षार्थं शब्दानाम् अनुशासनं कर्तव्यम् इत्युच्यते पारम्पर्येण पुरुषार्थसाधनमाः साधनताम् अस्य आह रक्षेति इत्युक्तौ परम्परया साक्षात् प्रयोजनं तावत् शब्दानाम् अनुशासनं परम्परया किं प्रयोजनं शब्दानुशासनस्य अथवा व्याकरणाध्ययनस्य इत्युक्तौ रक्षोहागमादीनि प्रयोजनानि तानि पुरुषार्थसाधनानि प्रयोजनानि तानि आह रक्षेति इति वक्ति प्रदीपकारः लोके लोपाद्यदृष्टं वेदे दृष्ट्वा भ्राम्येद् अवैयाकरणः इत्युक्तौ वर्णविकारादीन् लोके न दृष्टवान् कश्चन सः वेदे पश्यति चेत् तस्मै भ्रमः स्यात् कस्मै अवैयाकरणाय तस्मात् वैयाकरणस्तु न भ्रमति तस्मात् वैयाकरणः न भ्रमति वेदार्थञ्च अध्यवस्यति इत्युक्तौ ज्ञातुं शक्नोति इत्यर्थः न भ्रमति वेदार्थम् अध्यवस्यति वेदार्थञ्च अध्यवस्यति तस्मात् अध्येयं व्याकरणं तत्र लोप आगमयोः उदाहरणं ते वा अदुह्रे इति तत्र दुहेः लङः झस्य अत् आदेशे कृते लोपस्त्वात्मनेपदेषु इति अत् आदेशः यः कृतः तत्र लोपस्त्वात्मनेपदेषु इति तलोपः बहुलं छन्दसि इति रुटि सति रूपमेतत् अदुह्र इति रूपम् वर्णविकारः यथा उद्ग्राभञ्च निग्राभञ्च इति हृग्रहोर्भच्छन्दसि हस्येति वक्तव्यम् इति भकारः इत्युक्तौ ग्रह इत्यत्र यः हकारः तस्य स्थाने भकारः विधीयते उद्ग्रहः इत्यत्र उद्ग्राभ निग्राभौ च छन्दसि त्रिगुद्यमन निपातनयोः इति वचनात् उत्पूर्वात् ग्रहेः घञ्प्रत्ययः विहितः घञ्प्रत्यये विहिते उद्ग्राभम् इति रूपम् एवं लोप आगम वर्ण विकारान् यः वैयाकरणः सम्यक् जानाति सः एव वेदानां रक्षणं कर्तुं शक्नोति तस्माद् अध्येयं व्याकरणम् इत्युक्तम् अवगतम् आं महोदय पङ्क्त्यर्थः अवगतः खलु
आम् सत्यम् आम् अद्य विषयः किञ्चित् सरलः एव अतः हा हरि ओम् किम् अद्य विषयः तु किञ्चित् सरलः एव भाति अतः सम्यक्तया हरि ओम् अवगम् श्रूयते वा महोदये हरि ओम् श्रूयते मातृश्री हरि ओम् हरि ओम् श्रूयते वा आचार्य श्रूयते महोदय। श्रूयते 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 उच्यतां मातृश्री आम् आम् अत्र तर्हि अद्य समापयामो वा समापयामः इत्युक्तौ श्वः इतः परम् ऊह लघु लघु असन्देहादिप्रयोजनानि प्रत्येकं पश्यामः श्वः श्वः वर्गः आरभ्य अस्तु पश्यति वा महोदय तदेव एकवारम् इदानीं श्वः अष्टमी इति कृत्वा अस्माकं शास्त्रपरम्परानुसारम् अष्टमी चतुर्दशी पूर्णिमा अमावास्या प्रतिपत् इत्येवम् एतेषु दिनेषु कक्षाः न भविष्यन्ति अतः श्वः अपि कक्षा न भविता परश्वः आरभ्य पुनः अस्माकं कक्षाः यथापूर्वम् आरप्स्यन्ते यदि कक्षायां कश्चन सन्देहः भवति भवन्तः कथञ्चित् भवद्भ्यः यूट्यूब् लिङ्क् प्रेष्यमाणमस्ति तत्रापि भवन्तः अथवा भवत्यश्च गत्वा पठितुं शक्नुवन्ति इतोपि यदि सन्देहः अस्ति चेत् यत्र यत्र अस्माकं गणः ग्रूप् अस्ति तत्रापि भवन्तः सन्देशं प्रेषयितुं शक्नुवन्ति येन च तत्र सर्वेपि सन्ति भवताम् उत्तरस्वीकरणार्थम् आनुकूल्यं भवेत् अतः वयमत्र समापयामः योगेन चित्तस्य कौशल्यजी बताइए वेदना अस्ति तत्र PDF प्रेषितं वा महोदय PDF इदमेव मया किञ्चित् अन्यत् क्रियमाणमस्ति यतः अत्र किं मुद्रायाः कश्चन दोषः अस्ति बह्वत्र अतः अन्यत् क्रियमाणमस्ति यदि इदमेव अपेक्षितम् इदमेव वयं प्रेषयामः तदनन्तरं यद् समीचीनतया कृतं तद् अग्रे प्रेषयामः अधुना इदं प्रेष्यते सर्वेषाम् आनुकूल्यार्थम् अस्तु धन्यवादः तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम् योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि सर्वेभ्यः धन्यवादाः राम राम अनेके धन्यवादाः राम राम।